श्री हनुमत कवचम्। अस्य श्री हनुमत कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप छन्दः। श्री हनुमान देवता मारुतात्मज इति बीजम् अंजनासुनुरिति शक्तिः वायुपुत्र इति किलकम् हनुमत प्रसाद सिद्धर्थे जपे विनियोगः। उल्लंघ सिंधु सलिलं सलीलं यः शोकवहने जनकात्मजायः आदाय तेनैव ददाह लंका नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत करावक्ष जये पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरम् मामहनी पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेयवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम्। श्री आञ्जनेयभुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं
कृताभिलनाथ छितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु
बाहुसुग्रीवमन्त्रकृत करावक्ष जये पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेयवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम् श्री आञ्जनेयभुजङ्गस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनाथक्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य
कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरु पार्श्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम्। श्री आञ्जनेयभुजङ्गस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं
भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनादच्छितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादो वायुसुतः पातु रामदूतस्थदङ्गुलिः गुल्फो हरीश्वरः पातु
जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षोवालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम् श्री आञ्जनेयभुजङ्गस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनाथक्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय
जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति। उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं। जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः। आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः। वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत। करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः। कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः। ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु। शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं। मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा। ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः। दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम्। श्री आञ्जनेयभुजङ्गस्तोत्रम्।
प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्दीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनादच्छितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यादित्यसङ्कासम् उदारभुजविक्रमं
कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामहनी पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जनेवृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम् श्री आञ्जनेयभुजङ्गस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनाथक्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं
घनदृन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति उल्लङ्घसिन्धुसलिलं सलिलं यः शोकवहने जनकात्मजायः आदायते नैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यादित्यसङ्कासम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादो वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फो हरीश्वरः पातु जङ्घे चारणवल्लभं जानुनी मारुतिः पातु उरुपात्स्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु भग्देहि हृदयं च महाबलः वक्षो वालायुधः पातु अस्तनो चामितविक्रमः पार्श्वो जितेन्द्रियः पातु बाहुसुग्रीवमन्त्रकृत करावक्ष जयी पातु हनुमांश्च तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमतांवरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्त्रिप्रवणो नेत्रे देवगणः स्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवो मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामहनि पातु सर्वज्ञः पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्धयोः पातु सर्वदा ब्रह्मादिदेवता दत्त वरः पातु निरन्तरं यः इदं कवचं नित्यं पठेच्च शृणुयान्नरः
दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृतं तुभ्यं सकलमपि स्वयमाञ्जने वृतम् अपि निजजनरक्षणैकदीक्षो वसगदतीयमहानुप्रभावः इति श्री हनुमत्कवचम्। श्री आञ्जनेयभुजङ्गस्तोत्रम्। प्रसन्नाङ्गरागं प्रभाकाञ्चनागं जगद्धीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्याद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षं कृताभिलनादक्षितक्षिप्तपादं घनाक्रान्तभृङ्गं कटिस्थोरुजङ्घं वियद्वाप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुखे खगानां घनानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनाद्रन्तजम्भारिदम्भोलिभारं घनाद्रिन्तनिर्धूलकालोग्रदन्तं पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे गयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजं प्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः
पठन्नास्त्रतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति इति श्रीमदाञ्जनेय भुजङ्गप्रयाति स्तोत्रम्।